ओम श्री गुरवे नमः। श्री गणेशाय नमः। अथ श्री दत्तसहस्रनाम प्रारंभः। श्री दत्तात्रेयाय सच्चिदानंदाय सर्वांतरात्मने श्री सद्गुरवे परब्रह्मणे नमः। अथ ध्यानम्। बालार्कप्रभमिन्द्रनीलजटिलं भस्माङ्गरागोज्ज्वलं शान्तं नादविलीनचित्तपवनं शार्दूलचर्माम्बरं ब्रह्माद्यै सनकादिभिः परिवृतं सिद्धैर्महायोगिभिः दत्तात्रेयमुपास्महे हृदि मुदा ध्येयं सदा योगिनाम्। ॐ श्रीमान् देवो विरूपाक्षो पुराणपुरुषोत्तमः ब्रह्मापरो यतीनाथो दीनबन्धुः कृपानिधिः सारस्वतो मुनिर्मुख्यस्तेजस्वी भक्तवत्सलः धर्मो धर्ममयो धर्मी धर्मदो धर्मभावनः भाग्यदो भोगदो भोगी भाग्यवान् भानुरञ्जनः भास्करो भयः भर्ता भावभूर्भवतारणः कृष्णो लक्ष्मीपतिर्देवः पारिजातापहारकः सिंहाद्रिनिलयः शम्भुर्वेङ्कटाचलवासकः कोल्हापुरे श्रीजपवान् माहुरार्जितभिक्षुकः सेतुतीर्थविशुद्धात्मा रामध्यानपरायणः रामार्चितो रामगुरुः रामात्मा रामदैवतः श्रीरामशिष्यो रामज्ञो रामैकाक्षरतत्परः श्रीराममन्त्रविख्यातो राममन्त्राब्धिपारगः रामभक्तो रामसखा रामवान् रामहर्षणः अनसूयात्मजो देवो दत्तश्चात्रेयनामकः सुरूपः सुमतिः प्राज्ञः श्रीदो वैकुण्ठवल्लभः विरजस्थानकश्रेष्ठः सर्वो नारायणः प्रभुः कर्मज्ञः कर्मनिरतः नृसिंहो वामनोच्युतः कविः काव्यो जगन्नाथो जगन्मूर्तिरनामयः वत्स्यः कूर्मो वराहश्च हरिः कृष्णो महास्मयः रामो रामो रघुपतिः बुद्धः कल्की जनार्दनः गोविन्दो माधवो विष्णुः श्रीधरो देवनायकः त्रिविक्रमः केशवश्च वासुदेवो महेश्वरः सङ्कर्षणः पद्मनाभो दामोदरपरशुचिः श्रीशैलवनचारी च भार्गवस्थानकोविदः अहोबलनिवासी च स्वामी पुष्करिणीप्रियः कुम्भकोणनिवासी च काञ्चिवासी रसेश्वरः रसानुभोक्ता सिद्धेशः सिद्धिमान् सिद्धवत्सलः सिद्धरूपः सिद्धविधिः सिद्धाचारप्रवर्तकः रसाहारो विषाहारो गन्धकादिप्रसेवकः योगी योगपरो राजा धृतिमान् मतिमान् सुखी बुद्धिमान् नीतिमान् बालो ह्युन्मत्तो ज्ञानसागरः योगिस्तुतो योगिचन्द्रो योगिवन्द्यो यतीश्वरः योगादिमान् योगरूपो योगीशो योगिपूजितः काष्ठयोगी दृढप्रज्ञो लम्बिका योगवान् दृढः खेचरश्च कखः पूषा रश्मीवान् भूतभावनः ब्रह्मज्ञः सनकादिभ्यः श्रीपतिः कार्यसिद्धिमान् स्पृष्टास्पृष्टविहीनात्मा योगज्ञो योगमूर्तिमान् मोक्षश्रीर्मोक्षदो मोक्षी मोक्षरूपो विशेषवान् सुखप्रदः सुखः सौख्यः सुखरूपः सुखात्मकः रात्रिरूपो दिवारूपः सन्ध्यात्मा कालरूपकः कालः कालविवरणश्च बालः प्रभुरतुल्यकः सहस्रशीर्षा पुरुषः वेदात्मा वेदपारगः सहस्रचरणोऽनन्तः सहस्राक्षो जितेन्द्रियः स्थूलसूक्ष्मो निराकारो निर्मोहो भक्तमोहवान् महीयान् परमाणुश्च जितक्रोधो भयापहः योगानन्दप्रदाता च योगो योगविशारदः नित्यो नित्यात्मवान् योगी नित्यपूर्णो निरामयः दत्तात्रेयो देवदत्तो योगी परमभास्करः अवधूतः सर्वनाथः सत्कर्ता पुरुषोत्तमः ज्ञानी लोकविभुः कान्तः शीतोष्णसमबुद्धकः विद्वेषी जनसंहर्ता धर्मबुद्धिर्विचक्षणः नित्यतृप्तो विशोकश्च द्विभुजः कामरूपकः कल्याणोऽभिजनो धीरो विशिष्टः सुविचक्षणः श्रीमद्भागवतार्थज्ञः रामायणविशेषवान् अष्टादशपुराणज्ञः षड्दर्शनविजृम्भकः निर्विकल्पसुरश्रेष्ठो ह्युत्तमो लोकपूजितः गुणातीतः पूर्णगुणी ब्रह्मण्यो द्विजसंवृतः दिगम्बरो महाज्ञेयो विश्वात्मात्मपरायणः वेदान्तश्रवणो वेदी कलावान् निष्कलत्रवान् मितभाष्यमितभाषी सौम्यो रामो जयशिवः सर्वजित् सर्वतो भद्रो जयकाङ्क्षी सुखावहः प्रत्यर्थिकीर्तिसंहर्ता मन्दरार्चितपादुकः वैकुण्ठवासी देवेशो विरजस्नातमानसः श्रीमेरुनिलयो योगी बालार्कस्मकान्तिमान् रक्ताङ्गश्यामलाङ्गश्च बहुवेशो बहुप्रियः महालक्ष्म्यन्नपूर्णेशः सुधाकारो यतीश्वरः
सुरणरूपस्सुरणदायी मूलिकायन्त्रकोविदः अधीतमूलिकायन्त्रः भक्ताभीष्टप्रदो महान् शान्ताकारो महामायो माहुरस्थो जगन्मयः बद्धासनश्च सूक्ष्मांशी मिताहारो निरुद्यमः ध्यानात्मा ध्यानयोगात्मा ध्यानस्थो ध्यानसत्प्रियः सत्यध्यानः सत्यमयः सत्यरूपो निजाकृतिः त्रिलोकगुरुरेकात्मा भस्मोद्धूलितविग्रहः प्रियाप्रियसमः पूर्णः लाभालाभो समप्रियः सुखदुःखसमो ह्रीमान् हिताहितसमः परः गुरुर्ब्रह्मा च विष्णुश्च महाविष्णुः सनातनः सदाशिवो महेन्द्रश्च गोविन्दो मधुसूदनः कर्ताकारिता रुद्रः सर्वचारी तु याचकः सम्पत्प्रदो वृष्टिरूपो मेघरूपस्तपः प्रियः तपोमूर्तिस्तपोराशिस्तपस्वी च तपोधनः तपोमयस्तपःशुद्धो जनको विश्वसृग्विधिः तपःसिद्धस्तपःसाध्यस्तपः कर्ता तपः क्रतुः तपःशमस्तपः कीर्तिस्तपोदारस्तपोत्ययः तपोरेतस्तपोज्योतिस्तपात्मा चात्रिनन्दनः निष्कल्मषो निष्कपटो निर्विघ्नो धर्मभीरुकः वैद्युतस्तारकः कर्मा वैदिको ब्राह्मणो इति नक्षत्रतेजो दीप्तात्मा परिशुद्धो विमत्सरः जटीकृष्णाजिनपदो व्याघ्रचर्मधरो वशी यतेन्द्रियश्चिरवासी शुक्लवस्त्राम्बरो हरिः चन्द्रानुजश्चन्द्रमुखः शुकयोगी वरप्रदः दिव्ययोगी पञ्चतपो मासर्तु वत्सराननः भूतज्ञो वर्तमानज्ञः एवं ज्ञो धर्मवत्सलः प्रजाहितः सर्वहितो निन्द्यो लोकवन्दितः अकुञ्चयोगसम्बद्धो मलमूत्रसादिकः कनकीभूतमलवान् राजयोगविचक्षणः शकटादिविशेषज्ञो लम्बिकानीति तत्परः प्रपञ्चरूपी बलवान् एककौपीनवस्त्रकः दिगम्बरः सोत्तरीयः सजटः सकमण्डलुः निर्दण्डश्चासिदण्डश्च स्त्रीवेषः पुरुषाकृतिः तुलसीमालाधरो नित्यः रौद्रस्फटिकमालिकः निर्मालिकः शुद्धतरः स्वेच्छामरवान् परः ऊर्ध्वपुण्ड्रस्त्रिपुण्ड्राङ्को द्वन्द्वहीनः सुनिर्मलः निर्जटः सुजटो हेयो भस्मशायी सुभोगवान् मूत्रस्पर्शो मलस्पर्शो जातिहीनः सुजातिकः अभक्षभक्षो निर्भक्षो जगद्वन्दितदेहवान् भूषणो दूषणसमः कालाकालोदयानिधिः बालप्रियो बालरुचिर्बालवानतिबालकः बालक्रीडो बालरतो बालसङ्घवृतो बली बाललीलाविनोदश्च कर्णाकर्षणकारकः क्रयानीतवणिक्पण्यो गुडसूपादिभक्षकः बालवद्गीतसंहृष्टो मुष्टियुद्धकरश्चलः अदृश्यो दृश्यमानश्च द्वन्द्वयुद्धप्रवर्तकः पलायमानो बालाढ्यो बालहासः सुसङ्गतः प्रत्यागतपुनर्गच्छंश्चक्रवद्गमनाकुलः चोरवद्धतसर्वस्वो जनतार्किकदेहवान् प्रहसन् प्रवदन् दत्तो दिव्यमङ्गलविग्रहः मायाबालश्च मायावी पूर्णलीलो मुनीश्वरः माहुरेशो विशुद्धात्मा यशस्वी कीर्तिमान् युवा सविकल्पः सच्चिदाभो गुणवान् सौम्यभावनः पिनाकी शशिमौली च वासुदेवो दिवस्पतिः सुशिराः सूर्यतेजश्च श्रीगम्भीरोष्ठ उन्नतिः दशपद्मः त्रिशीर्षश्च त्रिभिर्व्याप्तो द्विशुक्लवान् त्रिसमश्च त्रितात्मश्च त्रिलोकश्च त्र्यम्बकः चतुर्द्वन्द्वस्त्र्यवनः स्त्रिकामो हंसवाहनः चतुष्कालश्चतुर्दंष्ट्रीगतिशम्भुः प्रियाननः चतुर्मतिर्महादंष्ट्रो वेदाङ्गी चतुराननः पञ्चशुद्धो महायोगी महाद्वादशवानकः चतुर्मुखो नरतनुरजयश्चाष्टविंशवान् चतुर्दशसमद्वन्द्वो मुकुराङ्को दशांशवान् वृषाङ्को वृषभारूढश्चन्द्रतेजः सुदर्शनः सामप्रियो महेशानश्चिदाकारो नरोत्तमः दयावान् करुणापूर्णो महेन्द्रो माहुरेश्वरः वीरासनसमासीनो रामो रामपरायणः इन्द्रो वह्निर्यमः कालो निरृतिर्वरुणो यमः वायुश्च रुद्रश्चेशानो लोकपालो महायशः यक्षगन्धर्वनागाश्च किन्नरः शुद्धरूपकः विद्याधरश्चाहिपतिश्चारणः पन्नगेश्वरः चण्डिकेशः प्रचण्डश्च घण्टानादरतप्रियः वीणाध्वनिर्वैनतेयो नारदस्तुम्बरुर्हरः वीणाप्रचण्डसौन्दर्यो राजीवाक्षश्च मन्मथः चन्द्रो दिवाकरो गोपः केसरी सोमसोदरः सनकशुकयोगी च नन्दीषण्मुखरागकः गणेशो विघ्नराजश्च चन्द्राभो विजयो जयः अतीतकालचक्रश्च तामसः कालदण्डवान्
विष्णुचक्रः त्रिशूलेन्द्रो ब्रह्मदण्डो विशुद्धकः ब्रह्मास्त्ररूपो सत्येन्द्रः कीर्तिमान् गोपतिर्भवः वसिष्ठो वामदेवश्च जाबालीकण्वरूपकः संवर्तरूपो मौद्गल्यो मार्कण्डेयश्च काश्यपः त्रिजटो गार्ग्यरूपी च विशनाथो महोदयः तुष्टानिशाकरः कर्म काश्यपश्चत्ररूपवान् जमदग्निः सर्वरूपः सर्वनादो यतीश्वरः अश्विनीरूपी वैद्यपतिर्गरलकण्ठोऽम्बिकार्चितः चिन्तामणिः कल्पवृक्षो रत्नाद्रिरुदधिप्रियः महाब्रह्माण्डरूपी च कालाग्निसमविग्रहः आधारशक्तिरूपी च कूर्मः पञ्चाग्निरूपकः क्षीरार्णवो महारूपो वराहश्च धतावनिः ऐरावतो जनः पद्मो वामनः कुमुदात्मवान् पुण्डरीकः पुष्पदन्तो मेघच्छन्नोभ्रचारकः सितोत्पलाभो द्युतिमान् दृढो रस्कस्वरार्चितः पद्मनाभः सुनाभश्च दशशीर्षशतोदरः अवाङ्मुखो पञ्चवक्त्रो रक्षाख्यात्मा द्विरूपकः स्वर्णमण्डलसञ्चारी वेदिस्थः सर्वपूजितः सुप्रसन्नः प्रसन्नात्मा स्वभक्ताभिमुखो मृदुः आवाहितः सन्निहितो वरदो ज्ञानवत्स्थितः शालिग्रामात्मकोऽध्यातो रत्नसिंहासनस्थितः अर्घ्यप्रियः पाद्यतुष्टश्चाचम्यार्चितपादुकः पञ्चामृतस्नानविधिः शुद्धोदकसुसिञ्चितः गन्धाक्षतसुसम्प्रीतः पुष्पालङ्कारभूषणः अङ्गपूजाप्रियः सर्वो महाकीर्तिर्महाभुजः नामपूजाविशेषज्ञः सर्वनामस्वरूपकः धूपितो दिव्यधूपात्मा दीपितो बहुदीपवान् बहुनैवेद्यसन्तुष्टः नीलाञ्जनविराजितः सर्वातिरञ्जितानन्दः सौख्यबान्धवलार्जुनः विरागो निर्विरागश्च यज्ञार्चाङ्गो विभूतिगः उन्मत्तो भ्रान्तचित्तश्च शुभचित्तः शुभाहुतिः सुरैरिष्टो लघिष्ठश्च बहिष्ठो बहुदायकः महिष्ठः सुमहोजाश्च बलिष्ठः सुप्रतिष्ठितः काशीगङ्गाम्बुमज्जनश्च कुलश्रीमन्त्रजापकः चिकुरान्वितबालश्च सर्वाङ्गलिप्तविभूतिगः अनादिनिधनोज्योतिः भार्गवाद्यः सनातनः तापत्रयोपशमनो मानवासो महोदयः ज्येष्ठश्रेष्ठो महारौद्रः कालमूर्तिः सुनिश्चयः ऊर्ध्वः समूर्ध्वलिङ्गश्च हिरण्यो हेमलिङ्गवान् सुवर्णस्वर्णलिङ्गश्च दिव्यमूर्तिर्दिवस्पतिः दिव्यलिङ्गो भो भव्यः सर्वलिङ्गस्तु सर्वकः शिवलिङ्गः शिवो मायोज्ज्वलस्तुज्ज्वललिङ्गवान् आत्मा चैवात्मलिङ्गश्च परमो लिङ्गपारगः सोमः सूर्यः सर्वलिङ्गः पाणियन्त्रपवित्रवान् सद्यो जातः तपोरूपो भवोद्भव अनीश्वरः तत्सविद्रूपः सवितावरेण्यश्च प्रचोदयात् दूरदृष्टिर्दूरगतो दूरश्रवणतर्पितः योगपीठस्थितो विद्वान् नमस्कारितरासभः नमस्कृतशुनश्चापि वज्रकुष्ट्यातिभीषणः ज्वलन्मुखः प्रतीवाणी खड्गोद्रावितप्रजः पशुघ्नश्च रसोन्मत्तो रसोर्ध्वमुखरञ्जितः रसप्रियो रसात्मा च रसरूपी रसेश्वरः रसादिदैवतो भौमो रसाङ्गो रसभावनः रसोन्मदो रसकरो रसेन्द्रो रसपूजकः रससिद्धः सिद्धरसो रसद्रव्यो रसोन्मुखः रसाङ्कितो रसपूर्णो रसदो रसिको रसी गन्धकादस्तालकादो गौरस्फटिकसेवनः कार्यसिद्धः कार्यरुचिर्बहुकार्यो न कार्यवान् अभेदी जनकर्ता च शङ्खचक्रगदाधरः कृष्णाजिनकिरीटी च श्रीकृष्णाजिनकञ्चुकः मृगयायी मृगेन्द्रश्च गजरूपी गजेश्वरः दृढव्रतः सत्यवादी कृतज्ञो बलवान् बलः गुणवान् कार्यवान् दान्तः कृतशोभो दुरासदः सुकालो भूतनिहितः समर्थश्चाण्डनायकः सम्पूर्णदृष्टिरक्षुब्धो जनैकप्रियदर्शनः नियतात्मा पद्मधरो ब्रह्मवाश्चानुसूयकः कुञ्छवृत्तिरनीशश्च राजभोगी सुमालिकः सुकुमारो जराहीनो चोरघ्नो मञ्जुलेक्षणः सुपादः सुङ्गुलीकश्च सुजङ्घः शुभजानुकः शुभोरुशुभलिङ्गश्च सुनाभो जघनोत्तमः सुपार्श्वः सुस्तनो नीलः सुवक्षश्च सुजतृकः नीलग्रीवो महास्कन्धः सुभुजो दिव्यजङ्घकः सुहस्तरेखो लक्ष्मीवान् दीर्घपृष्ठो यतिश्चलः उन्मीलितोन्मीलितश्च विशालाक्षश्च शुभ्रकः शुभमध्यः सुभालश्च सुशिरानीलरोमकः बिम्बोष्ठः शुभ्रदन्तश्च विद्युज्जुह्वः सुतालकः दीर्घनासः सुताम्राक्षः सुकपोलः सुकर्णकः विशिष्टाग्रो मणिस्कन्धः शिखिवर्णो विभावसुः
कैलासेशो विचित्रज्ञो वैकुण्ठेन्द्रो विचित्रवान् मनसेन्द्रश्चक्रवालो महेन्द्रो मन्दराधिपः मलयो विन्ध्यरूपश्च हिमवान् मेरुरूपकः सुवेशो नव्यरूपात्मा मैनाको गन्धमादनः सिंहाचलश्च वेदाद्रिः श्रीशैलः करचात्मकः नानाचलश्चित्रकूटो दुर्वासा पर्वतात्मजः यमुना कृष्णवेणीशो भद्रेशो गौतमीपतिः गोदावरीशो गङ्गात्मा शोणकः कौशिकीपतिः नर्मदेशस्तु कावेरी ताम्रपर्णीश्वरो जटी सरिद्रूपो नदात्मा च समुद्रस्सरिदीश्वरः ह्रादिनीशः पावनीशो नलनीशः सुचक्षुवान् सीतानदीपतिः सिन्धूरेवेशो मुरलीपतिः लवणेक्षुः क्षीरनिधिः सुराब्धिः सर्पिरम्बुधिः दयाब्धिः शुद्धजलधिस्तत्त्वरूपी धनाधिपः भूपालो मधुरागज्ञो मालवीरागकोविदः पौण्ड्रक्रियाज्ञः श्रीरागो नानारागार्णवान्तकः वेदादिरूपो ह्रीं रूपो ब्रह्मरूपः क्लीं विकारकः ब्रह्मयः क्लींमयो प्रख्यो हुम्मयः क्रोम्मयो भटः धीङ्मयो लुङ्मयो गाङ्गो घम्मयः खम्मयः खगः खम्मयोज्ञम् एष्टाङ्गो बीजाङ्गो बीजजम्मयः झङ्करष्टङ्करष्टङ्गो डङ्करो ठङ्करोणुकः तङ्करस्थङ्करस्तुङ्गः दन्तो मुद्रापरः सुदः दक्षो दण्डी दानवघ्नो अप्रतिद्वन्द्ववामदः धम्रूपो नं स्वरूपश्च पङ्कजाक्षश्च फम्मयः महेन्द्रो मधुभोक्ता च मन्दरेतास्तु भम्मयः रम्मयो रिङ्करो रङ्गोऽलङ्करः शम्मयः शूरः शङ्करः षण्मुखो हंसः शङ्करः शङ्करोक्षयः ओमित्येकाक्षरात्मा च सर्वबीजस्वरूपकः श्रीकरः श्रीपदः श्रीशः श्रीनिधिः श्रीनिकेतनः पुरुषोत्तमो सुखी योगी दत्तात्रेयो हृदि प्रियः तत्संयुतः सदा योगी धीरतन्त्रसाधकः पुरुषोत्तमो इति श्रेष्ठो दत्तात्रेयः सखीत्वान् वसिष्ठवामदेवाभ्यां दत्तः पुरुषैरितः इति श्रीशङ्कराचार्यस्वप्नावस्थायां दत्तात्रेयोपदेशितं सकलपुराणवेदोक्तप्रपञ्चार्थसारवतस्तोत्रं सम्पूर्णं श्रीगुरुदेवदत्त। ओम शान्तिः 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 शान्तिः।